अस्माकं भारतवर्षस्य प्रसिद्धाः विदुष्यः नारीकवयः श्रुत्यां कवितां श्रावयिष्यन्ति। धन्यवादः प्रीति गुजारा महोदया, धन्यवादः मीरा मैडम महोदया। वयं सर्वे एकत्रिताः अत्र लीना रस्तोगी महोदयानाम् आशीर्वाद प्राप्त्यर्थं। तासाम् आशीर्वादः अस्माकं कृते भगवत्याः सरस्वत्याः आशीर्वादतुल्यः एव भवति। अत्र प्रीति महोदयया उक्तं यत् काः विदुष्यः सन्ति। अहं तु चिन्तयामि अत्र न केवलं भारतवर्षस्य विदुष्यः महिलाः सन्ति, अपि तु अत्र सन्ति जनकतनया सीताः। अत्र सन्ति अस्माकं भारतीय परम्परायाः ज्ञान विज्ञान मूर्तयः गीताः। अत्र विद्यते गार्गी, अत्र विद्यते मैत्रेयी, अत्र विद्यते विज्जिका, अत्र विद्यन्ते केवलं कविताः कविताः कविताः। न कापि महिला, न कापि विदुषी अत्र, परन्तु सर्वाः एव सरस्वत्याः अवतारभूताः, कवितायाः अवतारभूताः वनिताः एव विद्यन्ते। ताः सर्वाः अहं प्रणमामि, नमस्करोमि। तासां कवितापाठमाध्यमेन न केवलम् इदम् अधिवेशनं समृद्धं सुदृढं सशक्तं भविष्यति, समग्रं जगदेव सशक्तं भविष्यति, समग्रं विश्वमेव सुदृढं भविष्यति, समग्रं विश्वमेव पवित्रं भविष्यति। अतः या नारी शक्तिः सा सामान्य शक्तिः न भवति। या नारी शक्तिः सा तु असाधारणा असामान्या शक्तिः। नारी मंगलकारिणी भगवती नारायणी कर्मसु, सा सर्वसु कर्मेषु कर्मसु एव सर्वेषु कर्मसु सा नारी भवति मंगलकारिणी भगवती स्वयं साक्षात् भगवती। सा एव नारायणी अस्माकं सर्वविध कर्मणि। सा तु देवी शक्ति तरंगिणी विजयिनी सौभाग्य सत्तायिनी। सर्वेषां कृते सौभाग्य प्रदानार्थं सा सर्वदा विराजमाना तेजस्विनी मनस्विनी कामिनी भाविनी मानिनी एव सा जननी अस्माकं। सा कान्ता पुरुषस्य वीरवनिता ऐश्वर्य संभूषिता दिव्या कल्पलता समग्र वसुधा रूपेण नामागता। समग्र वसु सुंदरा एव तस्याः अवतार स्वरूपिणी। अतः भवत्यः यात्र विद्यमानाः सन्ति ताः केवलं भारत भूखण्डस्य सामान्य महिलाः वा पवित्राः न भवन्ति। भवतां वाक्यमेव काव्यं भवति, भवतीनां वाक्यं भवतीनां वचनमेव कविता भवति। तत्र छन्दसः आवश्यकता नास्ति। भवतीनां वचनेव छन्दः सर्वदा न निरुध्यते, रसः न निरुध्यते, स्वरः न निरुध्यते। अतः दिव्या कल्पलता समग्र वसुधा रूपेण इयं मामागता। जा दिव्या वीरवनिता ऐश्वर्य संभूषिता सा एव अस्माकं सर्वस्वं भवति। अतः तस्याः संभूतं तस्याः उद्भूतं सर्वमेव अस्माकं जातेः सर्वस्वं, विश्वस्य सर्वस्वं, मानव समाजस्य सर्वस्वं भवति। सा जाया जननी वरेण्य भगिनी स्नेहांगिनी मानिनी कन्या। सा अस्माकं भगिनी, सा जाया, सा जननी, सा मानिनी, सा तु कन्या। कन्या तु असामान्या भवति। कन्या कम्र विनम्र लोल नयना कन्या धनन्याङ्गना। सा तु कन्या daughter is daughter throughout the life. A son is son, elegance is wife. सा धन्या कन्या कम्र विनम्र लोल नयना धन्या जनंता धन्या जनन्यांगना। सा गंगा जनकात्मजा वसुमती गीता जने वंदिता माता सर्वसुता श्रेयार्थ कविता शब्दार्थ रूपार्थिता। सा नारी, सा गीता, सा सावित्री, सा सत्यभामा सर्वार्थ समन्विता संभूषिता काचन अलौकिकी शक्ति। जस्या शक्तेः प्रसंगे उच्यते अतुलं तत्र तत्तेजः
सर्वदेव शरीरजं एकस्तं तदभुत्नारी व्याप्य लोकत्रयं प्रथम शैलपुत्री च द्वितीयं ब्रह्मचारी तृतीयं चंद्रघंटेति पुष्मांडेति चतुर्थकं पंचमं स्कंदमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रि च महाभायेति नवमं सिद्धिदात्री च नवदुर्गा प्रकृतिता श्रियं भवति सिद्धदात्री अस्माकम् अतः अद्य कविता पाठ्यते वा श्राव्यते सा कविता अनन्यलौकिकी कविता आनन्दस्य निर्झरिणी गङ्गायाः मन्दाकिन्याः प्रवाहस्वरूपिणी निरर्कल कलकलनादिनी सा कविता अस्माकं सर्वेषाम् आनन्दाय एव प्रकल्पते पुरुषकविनां तु कविता काव्यं तु कालिदासादिनाम् आनन्दाय प्रकल्पते किन्तु विज्जिकायाः कविता यदा अस्माभिः श्रूयते सरस्वत्याः स्वरः अस्माभिः यदा श्रूयते वयं चिन्तयामः मातृशक्तेः आशीर्वादः अस्मान् प्राप्यते अतः शंकराचार्येण उक्तं यद्यपि स महान् कविः महान् दार्शनिकः तथापि सः कथयति जगदम्बवित्रमत्र परिपूर्णा करुणामयी अपराध परम्परावृतं न हि माता समुपेक्षते सुतम् अतः जगदम्ब तव करुणा यदि स्यात् तर्हि कविता स्वयमेव आगमिष्यति तत्र कवितायाः प्राप्त्यर्थं शंकराचार्येण भगवत्याः शक्तेः आराधना कृता इति आनन्दलहर्यां विद्यते कदा काले मातः कथय कलिता नक्तकरसं त्रिवेयं विद्यार्थी तव चरण निर्निजलजलं प्रकृत्या मूकानामपि च कविता कारणतया कदा धत्ते मानि मुखकमलताम्बूलन सदा शंकराचार्यः जह महान् कविः विश्वगुरु सः कथयति हे माता कदा तव आशीर्वादं प्राप्य अहं कविः भविष्यामि अतः यथा मुखः कविः संजातः तव आशीर्वादं प्राप्य कालिदासः महाकविः विश्वकविः संजातः भवत्याः एव आशीर्वादं प्राप्य अतः इदं बुद्धीश्वरेण तत् आयोजनं कृतम् अधिवेशनं तत् सर्वश्रेष्ठं सर्वोत्कृष्टं सर्ववरिष्ठम् अधिवेशनमिति मन्ये ततः अनेन अधिवेशनं न केवलम् अस्माकं व्यासश्री परिवारः समृद्धः भविष्यति समग्रं विश्वमेव समृद्धं स्यात् अतः इयं जा कविता एषा सा कविता कवीन्द्रवनिता प्रीतिप्रदा शारदा इयं साक्षात् सरस्वती प्रीतिप्रदा कविता कवीन्द्रवनिता दाने सिन्धु समा प्रमा निरुपमा माने हिमा प्रोपमा माधुर्ये च रमा क्षमा स्वमहिमाधारेण श्री संभ्रमा माया मोहमयी विभातु भुवने काव्याश्रयी चिन्मयी यम तु कविता काव्याश्रयी चिन्मयी वाणी संप्रति विराजता संप्रति विजयता इति सर्वाभ्यः देवीभ्यः सरस्वतीभ्यः शीताभ्यः गीताभ्यः सावित्रीभ्यः सत्यभामाभ्यः अहं मदीयं प्रणामाञ्जलिं विनिवेद्य तासामाशीर्वादेन समग्रं विश्वं मधुमयं सुधामयम् अमृतमयं लोभनीयं शोभनीयं नमनीयं कमनीयं भवतु इति देव्याः आशीर्वादेन इति सम्प्रार्थ्य ये कनिष्ठाः कवयः अद्य विद्यन्ते ताभ्यः सर्वाभ्यः मम शुभकामनाः शुभाशीर्वादं विनिवेद्य वरिष्ठाः लीनारस्तुभिः प्रमुखाः याः कवयित्र्यः अद्य विद्यन्ते ताभ्यः सर्वाभ्यः प्रणामाञ्जलिं विनिवेद्य विरमामि विस्तरात् धन्यवादाः नमस्काराः भूरि भूरि धन्यवादाः महाभागाः भवतः प्रेरणावचोभिः आशीर्वचोभिश्च धन्याः वयं सत्यमेव कथितं भवद्भिः नारी तु नारायणी तरङ्गिणी मनस्विनी तेजस्विनी जननी भगिनी नैके नारी रूपा वर्णितः आचार्यवर्येण नारी गौरवं भवद्भिः गीतम् आचार्यवर्यः भवन्तः अस्माकं सर्वेषां कृते आदर्शरूपाः भवन्ति पथप्रदर्शकाः सन्ति संस्कृतसेवायै प्रचोदिताः वयम् अवश्यमेव भवद्भिः दर्शिते मार्गे यत्नशीलाः भविष्यामः कृतकृत्याः वयम् आचार्याणाम् आशीर्वचसा पुनरेकवारं नमो वाकं प्रशास्य अधुना वयम् अग्रे गच्छामः।
अस्माकं महत् सौभाग्यमिदं यत् अस्माभिः साकम् अद्य सारस्वत अतिथि रूपेण विश्रुतः विदुष्यः डॉक्टर मीरा द्विवेदी महाभागाः संलग्नः वर्तन्ते, यः देहली विश्वविद्यालयस्य संस्कृत विभागे प्राध्यापिकारूपेण कार्यभारं वहन्ति। एतासां महाभागानाम् आधुनिक संस्कृत साहित्ये एवं दर्शन साहित्ये विशेषं योगदानं वर्तते। एताभिः दशाधिकानि पुस्तकानां सम्पादनम् एवं लेखनकार्यं कृतम्। एतासां विदुषिणां 50 अधिकानि शोधलेखानि प्रकाशितानि। एतासां मार्गदर्शनेन नैके छात्राः शोधपदवीम् अधिगताः, नैकेश्च कार्यरताः। संस्कृत सेवायै नैकैः पुरस्कारैः सम्मानिताः सन्ति विदुष्यः। तेषु प्रमुखाः विद्यन्ते संस्कृत साहित्य पुरस्कार उत्तर प्रदेश संस्कृत संस्थान, विक्रम कालिदास पुरस्कार उज्जैन, अखिल भारतीय भारती मिश्र पुरस्कार राजस्थान, विविधा पुरस्कार उत्तर प्रदेश संस्कृत संस्थान इत्यादयः। एतासानां सुरभारती साधिकानाम् अस्मिन् व्यासश्री मंचे हरदं स्वागतं करोमि, तथा प्रसंगेऽस्मिन् स्ववचोऽपि अस्मान् अनुगृह्णन्तु इति निवेदयामि। डॉक्टर मीरा द्विवेदी महाभागा। ध्वनिः न श्रूयते। न श्रूयते। अधुना श्रूयते वदतु। एवं धन्यवादाः। वन्दे कवीन्द्र वक्तेन्द्र लास्य मंदिर नर्तकीं देवीं सूक्तिं परिस्पन्द सुन्दराभिनयोज्ज्वलाम्। अत्र समुपस्थिताः महिममयाः सत्पति महाभागाः अद्यतनीये कार्यक्रमे अध्यक्षपदम् अलङ्कुर्वाणा कविवर्याः श्रीमत्यः लीना रस्तोगी महाभागाः, कार्यक्रमस्य संयोजकाः श्रीमन्तः बुद्धेश्वर महाभागाः, अत्र समवेताः सहृदय हृदयोल्लासिकाः भावानुबन्धिन्यः कवित्र्यः, कार्यक्रमस्य सत्रस्यास्य संचालिका प्रीति पुजारा महाभागा, एवमेव लब्ध प्रतिष्ठाः कवयः रसिकाः श्रोतृवृन्दारकाः। महर्षि वेदव्यास शोध संस्थानस्य व्यासश्रीकुलेन समायोजिते एतस्मिन् सुमतः कवि समवायस्य तृतीय दिवसे वयं नारी कवि भारत्याः रसपानाय ऑनलाइन पटले समवेताः। प्रमोदस्यायं महान् अवसरः यत् देशस्य विविध प्रान्तेषु काव्य साधन निरताः कवयित्र्यः अत्र उपस्थिताः सन्ति। तासु बहूनि नामानि पूर्वश्रुतानि वर्तन्ते। उच्यते नरत्वं दुर्लभं लोके विद्या तत्र सुदुर्लभा, कवित्वं दुर्लभं तत्र शक्तिस्तत्र सुदुर्लभा। अद्य एतस्मिन् कवि समवाये नरत्वमपि विद्यते, विद्यापि विद्यते, कवित्वेन सह शक्तिः अपि राराज्यते। किं नाम का नाम शक्तिः? शक्तिः कवित्वस्य बीजभूतः संस्कार विशेषः। सा शक्तिः न स्त्रैणे पौरुषे वा तिष्ठति। यथोक्तं राजशेखरेण पुरुषवद योषितोऽपि कवि भवेयुः। संस्कारो हि आत्मनि समवैति न स्त्रैणं पौरुषं वा विभागम् अपेक्षते। अर्थात कवित्वं समवाय संबंधेन आत्मनि तिष्ठति। आत्मनः धर्मः अस्ति, न स्त्रीषु पुरुषेषु वा विद्यते, आत्मनि विद्यते।
वैदिक काले अनेकाः ऋषिकाः मन्त्रदृष्ट्या अभूवन्। बौद्ध कालेऽपि स्थविराणां बौद्ध भिक्षुकीणां कवित्वमयानि गीतानि खुद्दक निकाये द्रष्टुं शक्यन्ते। एवमेव पिज्जका, मारुला, मोरिका, शिलाभट्टारिका, विकटनितंबा, अवंति सुंदरी, प्रियंवदा, क्षमा देवी प्रचुराः कवयित्र्यः प्राचीन कालादेव काव्य रचना परा अभूवन्। अयं क्रमः सम्प्रति एकविंशत्यां शताब्द्यामपि अनवरतं दृश्यते इति महान् दोषः। यद्यपि मयि न विद्यते कवित्वशक्तिः, तथापि काव्यरसपानाय मया स्वीकृतिर्दत्ता। परं लोके दृश्यते सरसाम् आस्वाद्य विरसां प्रति न कोऽपि याति। अतः आदौ आत्मीयां विरसाम् एकां कवितां प्रस्तौमि। सम्प्रति भारतवर्षस्य स्वतन्त्रतायाः अमृत महोत्सवः प्रचलति। अतः श्रावयामि अस्माकं प्राक्तनीम् अपि चिरनवीनां संस्कृतिम् अधिकृत्य कानिचन छन्दांसि। शीर्षकम् अस्ति विश्ववारा व्यवस्था। विश्ववारा व्यवस्था। प्रतिमुनिततिभिर्या वनान्ते प्रसूता श्रवण मनन पूता संस्कृतिर्भारतीया। प्रतिमुनिततिभिर्या वनान्ते प्रसूता श्रवण मनन पूता संस्कृतिर्भारतीया। गमयति तमसहसा दीप्तमार्गं सुदीप्ता विलसति चिरमाद्या विश्ववारा व्यवस्था। विलसति चिरमाद्या विश्ववारा व्यवस्था। यजना विधि विधानैर् वेद वेदांग गोप्त्रे मख मुखरित मंत्रैः शांति विस्तारयित्री। यजना विधि विधानैर् वेद वेदांग गोप्त्रे मख मुखरित मंत्रैः शांति विस्तारयित्री। श्रुति विमल वितानैः ब्रह्म सायुज्य कर्त्री विदधति भुवनं सा नीदमेकं व्यवस्था। विदधति भुवनं सा नीदमेकं व्यवस्था। शम दम धृति शौचा क्रोध धी सत्यनिष्ठै। शौच अक्रोध, शौचाक्रोध दीर्घत्वात्। शम दम धृति शौचा क्रोध धी सत्यनिष्ठै व्रत विभव समूहै संस्कृतेः प्राणकल्पै। निज गुण गणनीयै सानराश्चेतयन्ति भुवन तिलक शोभा सम्मतेयं व्यवस्था। भुवन तिलक शोभा सम्मतेयं व्यवस्था। उपदिशति उपदिशति नरेभ्यो धर्ममर्थं च कामम्। उपदिशति नरेभ्यो धर्ममर्थं च कामम्। अथ च चरमलक्ष्यं सेवितुं याच मोक्षम्। निखिल निहित मर्मैश्चोदयित्री प्रजानां भव गुरुरिति लोके वर्धिता सा व्यवस्था। जननं मृतिजरा व्याधि दोषान् प्रणष्टुं। जननं मृतिजरा व्याधि दोषान् प्रणष्टुं रुचिर विषय भोगा हेलयोपेक्षितायै।
रुचिर विषय भोगा हेलयोपेक्षितायै सुगत जिन मुनीशहि सुगत जिन मुनीशैस्तैस्तपोभिर्विपुष्टा शमयति भवतापान् शङ्करीयं व्यवस्था शमयति भवतापान् शङ्करीयं व्यवस्था क्ववत विविध भाषा वेशभूषा विभिन्ना क्ववत विविध भाषा वेशभूषा विभिन्ना क्वनु विलसति राष्ट्रे नैकतायां सदैक्यम् अनेकतायां ऐक्यम् क्वनु विलसति राष्ट्रे नैकतायां सदैक्यम् हिमगिरिशिखरादासागरं यैक्यपाठान् अवगमयति देशं सैकताया व्यवस्था अनलतपनरुद्रेन्द्रादिदेवा विभिन्ना अनलतपनरुद्रेन्द्रादिदेवा विभिन्नाः न खलु सदिति तत्त्वं तत्पदस्तत्र भिन्नम् निगदति सततं सा तत्सदेकं त्रिकाले जयति सकल विश्वे द्वैत भावा व्यवस्था जयति सकल विश्वे द्वैत भावा व्यवस्था तमसि पतितलोकान् सर्वदा योद्धरन्ति तमसि पतितलोकान् सर्वदा योद्धरन्ति भव भयतापान् सर्वथा नाशयन्ति शिशिर सुभगतोषान् सन्ततं याहरन्ति लसतु शशिसिताभा शाश्वतीयं व्यवस्था लसतु शशिसिताभा शाश्वतीयं व्यवस्था एवमेव समयो विद्यते तर्हि एकमपि श्रावयितुम् इच्छामि। ठीक है, थैंक यू बेटा। ठीक, ओके। ओह आम् एतानि छन्दांसि श्रावयित्वा अहं विरमामि। फोटो तो ले लेना। तो ना हो तो साधु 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 बहुत शोभनम मैडम। तो ना हो तो कुछ ना हो। बहु सारो आसीत् मधुरम् आसीत् खलु मधुरमपि धन्यवादः धन्यवादः। हाँ प्रीति जी आगे बढ़ाइए, मैडम का खत्म हो गया। बहुत अच्छा कितना सुंदर कंठ मधुर कंठ में गाना गाया ना, बहुत अच्छा, बहुत शोभनम। वयं कृतकृत्याः अस्तु। भूरि भूरि धन्यवादाः महाभागाः। भवतीनां प्रेरणावचोभिः अनुगृहीतः वयं भवतीनाम् उपस्थितिरेव अस्माकं कृते सौभाग्यकारी जाता। काव्यशक्ति न स्त्रीणं पुरुषं विभाग अपेक्षते। नैके कवयित्रीणां सन्दर्भः भवद्भिः वेदकालात् तत्र उपस्थापिता। संस्कृत भारती गाथासु मधुरकण्ठेन भवद्भिः गीता। अनेकतायामपि एकता सन्देशः काव्यमाध्यमेन प्रदत्ता। मुखरिता पुलकितः कृत्कृत्यः वयं पुनरेकवारं धन्यवादान् निवेदयामि। अधुना कार्यक्रमं वयम् अग्रे सारयामः। अस्माकं महत्त्वं वर्तते यत् कार्यक्रमेऽस्मिन् अध्यक्षरूपेण अस्माभिः साकं संयुक्ताः सन्ति नागपुर महाराष्ट्रतः डॉक्टर लीना रस्तोगी महाभागाः। तपः कुर्वन्तीं पार्वतीं दृष्ट्वा यथार्थमेव उक्तं महाकवि कालिदासेन न धर्मवृद्धेषु वयः समीक्षते, किन्तु अहमपि अत्र वक्तुं कामये यत् न कर्मवृद्धेषु वयः समीक्षते। वयस्वी अस्मत् सर्वेभ्यः परिपक्वा प्रौढा वरिष्ठा ज्येष्ठा विद्यन्ते। डॉक्टर लीना रस्तोगी महाभागाः सदैव सातत्येन संस्कृत सेवा कर्मणि लीनाः एता लीना महाभागाः।
अधुना एका सेवानिवृत्तः किन्तु निवृत्त्यामपि अतीव प्रवृत्तिशीलः नागपुरस्य संस्कृतप्रचारिणी सभायाः अध्यक्षः। भवत्यः संस्कृतपण्डिता ज्ञानयोगी जीवनगौरव संस्कृतवती इत्यादयैः विशेषपुरस्कारैः सम्मानितः। अस्माकं सर्वेषां कृते प्रेरणास्रोतसमा विदुष्यः ज्ञानवृत्तः कवयत्री डॉक्टर लीना रस्तोगी महाभागः कार्यक्रमस्य प्रारम्भं तु अभवदेव। काव्यपाठाय अनुरुध्यते डॉक्टर लीना रस्तोगी महाभागः। धन्यवादाः। अभिरूपभूयिष्ठायै नागकविभागत्यै भूर्भुवः इतः पूर्वं नैकेषु कविसमवायेषु सहभागः आसीत् मम। आध्यक्षमपि निर्वृढं मया विगतसभासु, किन्तु कविसमवायस्य आध्यक्षं तु प्रथमवारमेव अत्र निर्वहामि। तस्मात् सर्वप्रथमं सर्वेषां स्वागतम् अध्यक्षरूपेण इति उक्त्वा अधिकं समयं तु न गमिष्यामि। अहं केवलं एकामेव रचनां श्रावयामि, किन्तु यदि समयः भवेत् तर्हि द्वितीयां। शीर्षकमस्ति तवैव दिव्यदर्शनम्। क्षणे क्षणे कणे कणे तवैव दिव्यदर्शनम्। क्षणे क्षणे कणे कणे तवैव दिव्यदर्शनम्। प्रभो विभो न यद्यपि त्वजामि देवतालयम्। क्षणे क्षणे कणे कणे तवैव दिव्यदर्शनम्। प्रफुल्लवल्लरीयुते वने मकरन्दगन्धिते। प्रफुल्लवल्लरीयुते वने मकरन्दगन्धिते तवैव चारु सुस्मितं दले दले अवभासते। तवैव चारु सुस्मितं दले दले अवभासते। समक्षमीक्ष ईश्वरं निकुञ्ज पुष्पमालिनं। प्रतीकमीश्वरस्य तत् यदेव रामणीयकम्। प्रतीकमीश्वरस्य तत् यदेव रामणीयकम्। तस्मात् क्षणे क्षणे कणे कणे तवैव दिव्यदर्शनम्। एतत्तु अभवत् रामणीयकम्। अधुना प्रवेगियानसङ्कुले पथि प्रसारयः करम्। प्रवेगियानसङ्कुले पथि प्रसारयः करम्। समुद्धरेत् परिस्खलत्पदं पतन्तमर्वकम्। समुद्धरेत् परिस्खलत्पदं पतन्तमर्वकम्। स्मरामि वीक्षतं जनं गजेन्द्रमोक्षकारणम्। स्मरामि वीक्षतं जनं गजेन्द्रमोक्षकारणम्। यदेव विघ्नः तत् सदैव रूपमैश्वरम्। यदेव विघ्नः तत् सदैव रूपमीश्वरम्। सदैव रूपमैश्वरम्। कलाविलास उज्ज्वलः प्रपूरयेद्यदा भुवन्। यद्विघ्नः तत्तु ऐश्वरं रूपमेव। कलापि कलाविलास उज्ज्वलः प्रपूरयेद्यदा भुवन्। उदात्तमूर्जितं तदा अनुभूयते युतं शिवम्। उदात्तमूर्जितं तदा अनुभूयते युतं शिवम्। सुसम्मुखीव मे कला विशारदा च शारदा। सुसम्मुखीव मे कला विशारदा च शारदा। नमाम्यहं कलाकृतिं च सर्जकं च सर्वदा। नमाम्यहं कलाकृतिं च सर्जकं च सर्वदा। किमर्थं? क्षणे क्षणे कणे कणे तवैव दिव्यदर्शनम्।
मनीषिणां कलावतां विपश्चितां च धीमतां मनीषिणां कलावतां विपश्चितां च धीमतां परिस्फुरद्युतिं भवां विलोकयामि यत्पतां तदा तदानुभूयते ज्योतिर्हिमं वनस्पतेः तदा तदानुभूयते ज्योतिर्हिमं वनस्पतेः किमर्थं यदेव भास्करं तदेव विद्महो जगत्पतेः यदेव भास्करं तदेव विद्महो जगत्पतेः तस्मात् क्षणे क्षणे कणे कणे तवैव दिव्यदर्शनम् प्रभो विभो न यद्यपि व्रजामि देवतालयम् क्षणे क्षणे कणे कणे तवैव दिव्यदर्शनम् तवैव दिव्यदर्शनम् तवैव दिव्यदर्शनम् अधुना किञ्चित् अष्टकामास्मि तर्हि पूजा महोदय वदतु यदि समयः अस्ति तर्हि किञ्चित् भारतम् उद्दिश्य किमर्थम् अद्य स्वातन्त्र्यमहोत्सवे तर्हि किञ्चित् यत् समयः अस्ति तर्हि वदतु अन्यथा विरमामि वदन्तु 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 धन्यवादः प्रीति जी आपका म्यूट है भारते भागता भारती गुंजतु भारते भारती गुंजतु किन्तु कथं स्यात् सा भारती भागता भारते भारता भारती गुंजतु उन्मनो मन्मन सोन्मदं नृत्यतु भारते भारता भारती गुंजतु उन्मनो मन्मन सोन्मदं नृत्यतु पश्यन्तु केचन दुर्गुणाः अपि सन्ति श्रूयताम् वक्रता कृष्णता दीर्घसूत्रात्मता वक्रता कृष्णता दीर्घसूत्रात्मता योषितां केशपाशे भवेत् सुस्थिता योषितां केशपाशः कृष्णा अपि भवेत् वक्रा अपि भवेत् दीर्घस्थिता अपि भवेत् वक्रता कृष्णता दीर्घसूत्रात्मता योषितां केशपाशे भवेत् सुस्थिता अन्यदेशे निवासं न सान्विष्यतु अन्यदेशे निवासं न सान्विष्यतु उन्मनो मन्मनः सोपमतं यतु भारते भारता भारती गुंजतु धन्यवादः धर्षितं कर्षितं वास्तु संघर्षितं धर्षितं कर्षितं वास्तु संघर्षितं कुत्र केवलं यन्त्रशालासु चेत् सम्मतं केवलं यन्त्रशालासु चेत् सम्मतं क्लेशलेशं न शेषं जगत् पश्यतु क्लेशलेशं न शेषं जगत् पश्यतु भारते भारता भारती गुंजतु दुर्गुणाश्चेद्यतां यान्तु नोपादपाः दुर्गुणाश्चेद्यतां यान्तु नोपादपाः धारिणी स्याद्धरा मोक्षः जीयुता धारिणी स्याद्धरा मोक्षः जीयुता शाखिनो मेदिनीं सुश्रया विभवतु पर्यावरणमपि भवेत् तस्मात् शाखिनो मेदिनीं सुश्रया विभवतु उन्मनो मन्मनः सोन्मदं नृत्यतु भारते भारता भारती गुंजतु भारते भारता भारती
धन्यवादः धन्यवादः विरमामि भूरि भूरि धन्यवादः महाभागः भवत्याः काव्यपाठेन हृदयवल्लकी संकृता कृत्कृत्या वयं नैकशः धन्यवादः भारतस्य भारत्याः वर्णनं सुचारुतया भवद्भिः सम्पादितम् अस्मिन् कवयत्री समवाये अस्माभिः साकम् अन्ये कवयत्रः वर्तन्ते देहलीतः सरिता शर्मा महाभागः जगन्नाथ संस्कृत विश्वविद्यालय पुरीतः पराम्बा योगमाया महाभागः काशी हिंदू विश्वविद्यालय वाराणसीतः मनुलता शर्मा महाभागः उत्तर प्रदेशतः सुरचना त्रिवेदी महाभागः अहमदाबाद गुजराततः रीता त्रिवेदी महाभागः केंद्रीय विश्वविद्यालय तिरुपतितः श्वेत पद्मा शतपति महाभागः कोलकातातः सुकन्या भट्टाचार्य रायगंजतः शिवली बर्मन तथा प्रयागराजतः श्रुति संस्कृति विस्वाल इत्यादयः एताः संस्कृत कवयत्रः स्वकाव्यानि प्रस्तूय अस्मान् ब्रह्मानन्दाचार्येण यथार्थमेव उक्तं यत् कविसृष्टिः ब्रह्मणः सृष्टिः श्रेष्ठा परा वा भवति कविवाण्याः महत्त्वं प्रतिपादयन् स कथयति नियतिकृत नियमरहितां आह्लादेकमयीं अनन्यपरतन्त्रां नवरसरुचिरां निर्मितिम् आददति भारती कवैर्जयति तर्हि आगच्छन्तु वयमपि कविभारत्याः जयघोषं करवाम कवयत्रीणां स्वागतं कृत्वा एतासां रसभरिताः मधुरा गिरः वयं शृणुमः नारी कविभारती कार्यक्रमस्य अधुना वयं प्रारम्भं करिष्यामः सर्वाः कवयत्र्यः अनुरुध्यन्ते समयमर्यादा पालनाय 5-7 निमेषेण स्वकार्यं पूर्णं भवेत् इति अवधानं रक्षणीयं यतो हि वयं सर्वाः कविभारती श्रोतुं शक्नुमः तर्हि प्रथमं तावत् अहं काव्यपाठाय निवेदयामि देहली विश्वविद्यालयस्य कमलानेहरू महाविद्यालये संस्कृत प्राध्यापिकारूपेण कार्यभारं वहन्ति डॉक्टर सरिता शर्मा महाभागाः एताः सरस्वती साधिकाः संस्कृत विदुष्यः भारतस्य ICCR इंडियन काउंसिल ऑफ कल्चरल रिलेशन भारतीय सांस्कृतिक संबंध परिषद इति शाखायाः विदेशेषु संस्कृत भाषा शिक्षणार्थं नियुक्ताः अधिकृताः प्राध्यापिकाः सन्ति एताः CV रामन पोस्ट डॉक्टर उपाधिना अपि भूषिताः विदुषयः सन्ति कार्यरचनायाम् एतासां विशिक्षा रुचि वर्तते तर्हि वयं शृणुमः कवयत्री डॉक्टर सरिता शर्मा महाभागः सरिता शर्मणः स्वागतमस्ति अत्र सर्वेभ्यः नमो नमः मम मुक्तक छन्दसि लिखितमस्ति एका कविता एतस्याः शीर्षकमस्ति आत्मनिर्भरं भारतम् अगाहत गलवानोपत्यकां यत् आचामात् पराजयम् अगाहत गलवानोपत्यकां यत् आचामात् पराजयम् ननु भारतीयैः भेष्यति चीनं मूल्यविहीनं कोरोना जनकं दुष्कृत्येषु लीनं शत्रून् कृन्तति नूतना नीतिः उत्पादको अहमुपभोक्तापि मदीयः देशः मम व्यापारः अत्रोत्पादनं मे अधिकारः शत्रून् कृन्तति नूतना नीतिः उत्पादको अहमुपभोक्तापि मदीयः देशः मम व्यापारः अत्रोत्पादनं मे अधिकारः उन्नतिमार्गः आविष्कृतः विपणिभ्यः चीनं बहिष्कृतः स्वदेश निर्मितं क्रेष्यामः विश्वे चापि प्रेष्यामः भारतीयाः हि जनाः भारतस्य सम्पदा मा आत्मम् उत्तिष्ठत् युष्माकं नूतन भूमिका राष्ट्रनिर्माणस्य कालोऽयं चिनुत सकलं बलम् अश्नुध्वमखिलं जगत् मिलित्वा वयं घोषयामः आत्मनिर्भरं भारतं करिष्यामः कृषकाः कृषिबलेन श्रमिकाः स्वकीयेन श्रमेण वैज्ञानिकाः आविष्कृतेन सैनिकाः युद्धकौशलेन चिकित्सकाः आयुर्विज्ञानेन अभियन्तारः निर्माणेन आचार्याः आचारत्वेन कवयः कविक्रतुत्वेन कश्चन मार्गमन्वेष्यामः मिलित्वा वयं जेष्यामः विपदमेतां भङ्क्ष्यामः आत्मनिर्भरतां प्राप्स्यामः मिलित्वा वयं घोषयामः आत्मनिर्भरं भारतं
करिष्यामः आत्मनिर्भरं भारतं करिष्यामः। धन्यवादाः। धन्यवादाः, भूरि भूरि धन्यवादाः। भवतीनां काव्यपाठेन सारस्वतत्वम् उद्घाटितं, मानसिकन्दरा आन्दोलिता, आत्मनिर्भरं भारतं भवेत् इति सन्देशं प्राप्तं, राष्ट्रीयभावना पूरितं काव्यं श्रुत्वा धन्याः वयम्। अधुना काशी हिन्दू विश्वविद्यालयस्य संस्कृतविभागस्य कलासंकाये सेवारता प्रोफेसर डॉक्टर मनुलता शर्मा काव्यपाठाय अनुरुञ्जन्ते। संस्कृतभाषायां विशेषयोगदानाय भवती नैकैः विशिष्टसम्मानैः सम्मानिताः सन्ति। तेषु प्रमुखाः सन्ति कालिदास विक्रम पुरस्कार, उत्तरप्रदेश संस्कृत संस्थान विशेष पुरस्कार, अखिल भारतीय विद्वत् परिषद पक्षतः विद्वत् भूषण पुरस्कार इत्यादयः। संस्कृत विदुषः कवयित्र्यः मनुलता शर्मा श्लोकेन एकेन आह्वानं क्रियते। सुसंस्कृता सरस्वती विराजिता गले सदा, महोज्ज्वलः सदैव कीर्ति भास्करो प्रकाशते। सुधाझरीव काव्यमाधुरी प्रवाहिता यया, समादरेण स्वागतं करोम्यहं कलाप्रिये। व्यासश्रीमञ्चे भवतीनां शोभनं शोभनम् अतिशोभनम् इति पुजारा महोदया। सम्मान्याः सभाध्यक्षवर्याः डॉक्टर लीना रस्तोगी महोदया, सारस्वता तिथिरूपेण समागताः आचार्या प्रोफेसर मीरा द्विवेदी वर्याः, संयोजिकाः डॉक्टर प्रीति पुजारा महोदयाः, व्यासश्री परिवारस्य सदस्याः, संरक्षकाः, समग्रेपि भारते विशिष्ट विद्वांसः इति रूपेण समाख्याताः प्रोफेसर हरे कृष्ण श्रुतपति महोदयाः, समग्रस्यापि कार्यक्रमस्य संयोजकाः कल्पयितारः डॉक्टर बुद्धदेव षडङ्गी महोदयाः, अन्ये समेऽपि समुपस्थिताः श्रोतारः, कवयित्र्यः, समेषां सर्वासां मत्पक्षतः यथायोग्यं स्नेहाभिनन्दनानि। अस्मिन् कार्यक्रमे अहं चित्ते वरीवर्तु मे इति शीर्षकेण शार्दूल विक्रीडित छन्दसि निबद्धाम् अष्टदल पदात्मिकां रचनाम् इष्टदेवता चरणकमलेभ्यो समर्पणम् इति रूपेण प्रस्तौमि। चित्ते वरीवर्तु मे। सर्वप्रथमं काश्याः वर्णनमस्ति। प्रातः सूर्यविभा ऋणाधरयुता गंगा मन्दामगा, वेदध्वान धुरीण धर्म विपुला, वन्द्या वटूनां गणाः। प्रातः सूर्यविभा ऋणाधरयुता गंगा पिमन्दापगा, वेदध्वान धुरीण धर्म विपुला, वन्द्या पटूनां गणाः। क्रोडे ढुण्ढि गणेश धृत् स च शिवः गौरी भुजालङ्घितः। क्रोडे ढुण्ढि गणेश धृत् स च शिवः गौरी भुजालिङ्गितः। काशी धन्यतमा विमुक्तिमतिदा, चित्ते वरीवर्तु मे। काशी धन्यतमा विमुक्तिमतिदा, चित्ते वरीवर्तु मे। अन्यस्मिन् पद्ये उज्जयिन्याः वर्णनमस्ति। या क्षिप्रा तटसङ्गता हर हरेत्यानन्द शब्दान्विता। या क्षिप्रा तटसङ्गता हर हरेत्यानन्द शब्दान्विता। या श्रीमङ्गलनाथ पूजित पदा
या कालिकाधिष्ठिता या नूनं कविकालिदास कविता धन्या धरा निर्जरा सावंती शिवसेविताद्भुतवरा चित्ते वरीवर्तु मे। अन्यस्मिन् पद्ये काश्याः अधिष्ठात्र्याः देव्याः अन्नपूर्णायाः वर्णनमस्ति। या विश्वं परिपालयत्यनुदिनं दर्वीकराग्राम्बुजा या विश्वंभर विश्वनाथमहिषी माता समेषां शिवा या विश्वं परिपालयत्यनुदिनं दर्वीकराग्राम्बुजा या विश्वंभर विश्वनाथमहिषी माता समेषां शुभा सस्मेरानन संयुता सकरुणा मातान्नपूर्णा शुभा भक्ति प्रीति सुधान्विता सुविमला चित्ते वरीवर्तु मे। अस्मिन् पद्ये भगवत्याः वैष्णवी देव्याः वर्णनमस्ति। त्रैकूटाचलसंस्थिता भगवती लोकेश्वरी वैष्णवी सर्वानन्दविधायिनी मृदुमयी सर्वार्थदा सर्वदा त्रैकूटाचलसंस्थिता भगवती लोकेश्वरी वैष्णवी सर्वानन्दविधायिनी मृदुमयी सर्वार्थदा सर्वदा यस्या रम्यकृपा कटाक्ष विभवः मोमुद्यते मे मनः साम्बा भैरव संयुतानुदिशं चित्ते वरीवर्तु मे। साम्बा भैरव संयुतानुदिवसं चित्ते वरीवर्तु मे। अत्र मर्यादा पुरुषोत्तमस्य भगवतः श्रीरामस्य वर्णनमस्ति। अस्मिन् पद्ये मर्यादा जलधारणेन भुवने सर्वोत्तमो यो मतः सद्धर्माचरणेन कालपटले येनाङ्कितं स्वं यशः। मर्यादा जलधारणेन भुवने सर्वोत्तमो यो मतः सद्धर्माचरणेन कालपटले येनाङ्कितं स्वं यशः। सोऽयं राजमणिः महानरमणिः सीतामणिः श्रीमणिः श्रीरामो हृदयाम्बुधौ स्वकृपया चित्ते वरीवर्तु मे। श्रीरामो हृदयाम्बुधौ स्वकृपया चित्ते वरीवर्तु मे। और अस्मिन् पद्ये भगवतः श्रीकृष्णस्य वर्णनमस्ति। यो वृन्दावनशात्वले प्रतिदिनं गोपीजनालिङ्गितः रम्ये रासरसे निमग्नहृदयो दिव्यं सुखं वर्षति। यो वृन्दावनशात्वले प्रतिदिनं गोपीजनालिङ्गितः रम्ये रासरसे निमग्नहृदयो दिव्यं सुखं वर्षति। श्रीराधा वदनारविन्दमधुपो मन्दस्मितैः सत्स्वयं चित्तं चोरयतीह सर्वजगतां चित्ते वरीवर्तु मे। चित्तं चोरयतीह सर्वजगतां चित्ते वरीवर्तु मे। अत्र भगवतः हनुमतः वर्णनमस्ति। यः श्रीरामपदाब्जयो प्रतिदिनं भक्त्यैव भृङ्गायितः दिव्यैः
बुद्धिबलादिकैः सुमहितः स्वर्णाभदेनान्वितः यः श्रीरामपदाब्जयोः प्रतिदिनं भक्त्यैव भृङ्गायितः दिव्यैः बुद्धिबलादिकैः सुमहितः स्वर्णाभदेनान्वितः आर्तित्राणपरायणः स्मितमुखः नित्यं समाधौ रतः इष्टः सङ्कटमोचकः स हनुमांश्चित्ते वरीवर्तु मे। और अन्तिमे पद्ये प्रणवाक्षरस्य वर्णनमस्ति। वेदज्ञानतनूरुहस्य विमलं यद्बीजरूपं स्थितं यद्ब्रह्माण्डविधिं सदा वितनुते देवादिसृष्ट्या भवेत्। वेदज्ञानतनूरुहस्य विमलं यद्बीजरूपं स्थितं यद्ब्रह्माण्डविधिं सदा वितनुते देवादिसृष्ट्या भवेत्। यन्मन्त्राक्षरपूर्वकं सुनिहितं सिद्धिप्रदं सर्वदा तत् पुण्यं प्रणवं स्मरामि सततं चित्ते वरीवर्तु मे। तत् पुण्यं प्रणवं स्मरामि सततं चित्ते वरीवर्तु मे। धन्यवादः। लड़कियों का नाम ग्रुप वाला लिखा। भूरि भूरि धन्यवादः महाभागः। फाइनल में ये तो है क्या? भवतीभिः शार्दूलविक्रीडित छन्दसा प्रस्तुता काव्यवैखरी रसभावपरिपूर्णा मधुरा हृदयतोषिणी काव्यवैखरी चासीत्। भावप्रवणता एवं संवेदनशीलता भवतीनां काव्यकदम्बके स्पष्टमासीत्। अनुगृहीतः वयं अधुना भगवान दीन आर्य कन्या स्नातकोत्तर महाविद्यालय लक्ष्मीपुर खेरी उत्तर प्रदेशतः अस्माभिः साकं संलग्नः वर्तन्ते डॉक्टर सुरचना द्विवेदी महाभागः। एतः महाभागः संस्कृत एवं हिंदी उभय साहित्ये स्वलेखन्यां सर्जन सेवायै महाविदुष्यः नैकैः सम्मानैः पुरस्कृतः जातः, यथा सुषमा सारस्वत सम्मान, साहित्य शिरोमणि सम्मान, छन्दरचना सम्मान, अंतरराष्ट्रीय सृजन सम्मान इत्यादयः प्रमुखाः सम्मानाः वर्तन्ते। एतः विदुष्यः कवयित्री सुरचना द्विवेदी काव्यपाठाय अनया पंक्तया मया आह्वयते। काव्यसुधारसं येष्टं व्यापाययति सन्ततं शारदा तनयां शुभ्रां सुरचनामाह्वयाम्यहम् सुरचनाम् आह्वयाम्यहम्। सर्वेभ्यो नमो नमः। नमः पुरस्सरं महर्षि वेद व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्रद्वारा आयोजितस्मिन् विशाले कवि समवाये नारी कवि भारती इत्यस्मिन् तृतीये सत्रे भवतीनां समेषाम् अभिनन्दनं विधाय अस्य कार्यक्रमस्य आयोजकानां संयोजकानां सुष्ठु संचालिका भगिनी प्रीति पुजारा महोदयानां अध्यक्षवर्याणां सारस्वतातिथि महोदयानां प्रति सर्वेषां प्रति करबद्ध निवेदनं करोमि। आदौ गुरुवन्दनां प्रस्तूय अनन्तरं काव्यपाठं करोमि। सतर्कावर्तरम्या यमनियम जला शास्त्रधारा प्रवाह सत्यानुष्ठानकूला गुरुतर कुलिना ज्ञानदानोत्तरंगा विद्योद्यत स्वच्छपेना शुचिपथ गमना ब्रह्म विद्यावगाः पुण्यौघं सावितन्यात् विबुधनुतपदा श्री गुरोर्ज्ञानगंगा
राजतां मातृभूमिः। राजतां मातृभूमिर्वरा वर्धतां मङ्गलं भारते। राजतां मातृभूमिर्वरा वर्धतां मङ्गलं भारते। लोकवन्द्या कवीनां च वाणी भवेत् शङ्करश्चैव कुर्यात् सदा मङ्गलम्। मातृभूमेर्महत्त्वं परं भारते मङ्गलायैव तस्या शुभं शंसनम्। देवतावत् सदा पूज्यते मानवै गीयते चारुवृत्तं तदीयं प्रियं। सादयाया निधिर्भक्ति सौख्यंकरी मार्दवं भाति यस्या सदा लादकं। यन्ममत्वं परं तत्र संतिष्ठते तन्न सत्यं क्वचित् दृश्यते भूतले। पूर्णताया समाजस्य संराजते यच्च दिव्यं विधानं विधेर्वर्तते। मङ्गलानां परं मङ्गलं यच्च तत् मातृभूमेर्प्रसादः परं कारणम्। चेद्रसो यो धराया परो वर्तते या च सौभाग्य रेखा नराणां नवा। या तु सिद्धिर्विधानस्य संशोभते मातृभूमिर्मदीयास्ति हेतु सदा। या धरा गौरवं या धरा भूषणं लोककल्याण कर्त्री प्रशस्ता शुभा। यत्र सम्भूय सर्वे गुणा भान्ति ते कोविदैर्मातृभूमिः सदा वन्द्यते। मङ्गलं ते वपुर्मङ्गलं सुस्मितं मङ्गलं ते विभुत्वं रसे राजते। मङ्गलं ते वचो मङ्गलं चिन्तनं दर्शनं मङ्गलायैव ते राजते। स्वर्गलोकादपि श्रेयसी सर्वथा मातृभूमिः सदा कोविदैर्भाव्यते। गीयते या सुरैर्मानवैः सर्वदा तां तु नत्वा प्रमोदामहे भारते। भाति सर्वत्र शक्तिस्त्वदीयैव सा त्वां विना शक्तिहीनं जगज्जायते। दाहिका शक्तिरुग्रास्ति वह्नौ तु ते शब्दरूपासि खेत्वं कलानां निधि। त्वं तु दातुं सत्सुधां सर्वदा तत्परा मङ्गलायैव मे चेतना त्वं शुभे। त्वं च तत्सेरसं चैव भावं नवं सौख्ययोगेन दुःखानि हर्तुं क्षमा। राष्ट्र स्वातंत्र्य हेतोर्हि मे जीवनम् अन्यथा जीवनं नैव तज्जीवनं। रोचते नोपरायत्त रूपं तमः राष्ट्रमुक्तिः प्रदीप्तिः सदा काम्यते। नास्ति चिंता शरीरं भवेत् वा न वा नास्ति चिंता धनं यातु संयातु वा। लोकमध्ये स्तुतिर्वापि निंदा भवेत् पूजिता मातृभूमिः सदा संभवेत्। राजते यत्र रम्या धरा श्यामला लोक कल्याण कर्त्री सदा नंदिनी।
स्यन्दते शीततोया सुधावर्षिणी हलादिनी वै तरङ्गैर्मुदा क्रीडति अस्ति मध्ये त्रिलोकं तु यत् सुन्दरं स्वर्गलोके च या श्रीपरा राजते चारुशोभाद्रुमाणां च या नन्दति मातृभूमौ तु सा सर्वदा शोभते राजतां राजतां मातृभूमिर्वरा वर्धतां वर्धतां मङ्गलं भारते लोकवन्द्या कवीनां च वाणी भवेत् शङ्करश्चैव कुर्यात् सदा मङ्गलं शङ्करश्चैव कुर्यात् सदा मङ्गलम् प्रणमामि विरमामि नैकशः धन्यवादः महाभागः अरलसरलरीत्या प्रस्तुता भवत्या सुरचना नूनं काव्यवसन्ते सुरम्याः लीलाः रचयन्ति सहृदयहृदयान् मधुरभावैरसिञ्चत् मातृभूमि मे सदा राजतां मातृभूमि मे सदा वर्धतां मातृभूमि यशोगानं सुमधुरकण्ठेन गीतं भवतिभिः भवत्याः रचनया पुनरेकवारं वयं सर्वे कृतकृत्यः भवामः धन्यवादान् ज्ञापयामि महाभागः धन्यवादः कार्यक्रमम् अधुना वयम् अग्रे सारयामः निवसन्ति सुरः स्वर्गे निवसामो वयं भुवि किं वा काव्यरसस्वादु किं वा स्वादयसि सुधा अवश्यमेव कथयितुं शक्यते यत् काव्यरस एव स्वादु भवति न तु सुधा काव्यरसपानाय यात्रायां वयम् अग्रे सरिष्यामः श्री जगन्नाथ संस्कृत विश्वविद्यालय पुरीतः अस्माभिः साकम् अद्य संलग्नाः सन्ति डॉक्टर पराम्बा योगमाया केन्द्रीय साहित्य अकादमी देहली द्वारा भवत्यः युवा गौरव पुरस्कारेण सम्मानितः एतः विदुषी कवयित्र्यः अहं निवेदयामि यत् काव्यपाठेन अस्मान् काव्यरसिकान् प्रणयन्तु इति डॉक्टर पराम्बा श्री योगमाया सर्वेभ्यः सर्वाभ्यश्च नमो नमः। महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्र पक्षतः 75तम स्वाधीनता दिवस महोत्सव अवसरे अत्र तृतीयसत्रे नारी कवि भारती इति या काव्यगोष्ठी समायोजिता वर्तते तत्र उपस्थितेभ्यः सभापति वर्याभ्यः लीना रस्तोगी महोदयाभ्यः मम प्रणामः। अत्र यत्र ते उपस्थिताः पूज्येभ्यः गुरुभ्यः प्रोफेसर हरिकृष्ण सत्पथी वर्येभ्यः प्रोफेसर बनमाली विश्वाल महोदयेभ्यः प्रोफेसर मदीयेभ्यः गुरुभ्यः राधामाधवदास महोदयेभ्यः पूज्येभ्यः अत्र आचार्य वर्येभ्यः प्रमोदचंद्र मिश्र वर्येभ्यः मीरा द्विवेदी इति सारस्वत अतिथिभ्यः पद्मावती विश्वाल महोदयाभ्यः अत्र संयोजिकाभ्यः प्रीति पुजारा महोदयाभ्यः रीता त्रिवेदी महोदयाभ्यः अत्र जे कर्णधाराः बुद्धेश्वर षडङ्गी महोदयेभ्यः रीता त्रिवेदी मनुलता शर्मा महोदयाभ्यः इति सर्वाभ्यः मम प्रणति ततिं विनिवेद्य अत्र प्रथमं तत्र काव्यं भारतभूः इति अहं श्रावयामि। वीरभू शूरभू शत्रुहा भूरियं वीरभूः शूरभू शत्रुहा भूरियं त्वन्तु अत्र वीरजाजेय विक्रमावह त्वन्तु अत्र वीरजाजेय विक्रमावह पुण्यभू तीर्थभू कीर्तिभू भूरियं पुण्यभू तीर्थभू कीर्तिभू भूरियं त्वं चात्र धीरेषु धैर्यशौर्यमापक त्वं चात्र धीरेषु धैर्यशौर्यमापक धन्यभू मान्यभू देवभू भूरियं धन्यभू मान्यभू देवभू भूरियं त्वं चात्र वीरत्व
वीरतु तीर्थभूस्थापक त्वं चत्र वीरतु तीर्थभूस्थापक इति तत्र द्वितीयां तत्र कवितां स्वच्छता इति शीर्षकेण नाशयन्ति तमुङ्गानि दीपानामावली यथा निवारयति भादीप्तिर्मनोमालिन्यमेव च जीवानां प्रवृत्तिर्भिन्ना निवृत्तिस्तु तथाविधा क्रियताम् आत्मविकासाय प्रयत्नं परमाधिया मनसां शुद्धसत्त्वानां पात्राणाम् इव स्वच्छता मनसां शुद्धसत्त्वानां पात्राणाम् इव स्वच्छता कथं काशिष्यते ज्योतिर्ज्ञानस्य भक्तिरेव वा कथं काशिष्यते ज्योतिर्ज्ञानस्य भक्तिरेव वा जनिर्यस्य मृतुः तस्य नाकोऽस्ति चिरजीविः जनिर्यस्य मृतुस्तस्य नाकोऽस्ति चिरजीविः यशो हि जीवति लोके जरामृत्युभयं विना यशो हि जीवति लोके जरामृत्युभयं विना तृतीयां सावित्री इति सा विजितवती मृत्युम् अंधकारजालं प्रत्यानीतं चित्तत्वं नवजीवनार्थं सर्वपरिजनानां सा आलोकवर्तिका नवचेतनायाः ज्योतिः सावित्र्या आपादिता नवचेतनायाः ज्योतिः सावित्र्या आपादिता सावित्री सत्यसङ्कल्पा सत्यवतः कृते आनन्दमयी अवस्थायाः तन्मात्रा स्वरूपा जन्म मृत्योः गतागतं भेदन परा सा प्रेम्णा जयति कृन्तनं चिरन्तनि सतः धन्यवादाः सर्वेभ्यः नमो वचांसि विनिवेद्य विरमामि बहुशः धन्यवादः भगिनी भवत्कण्ठाश्रिता लीलामयी काव्यसुन्दरी नूनं कल्पना विचरन्ति काव्यरसिकां नन्दन्ति मनसि सुधामसिं च भवतीनां मनोहारिण्या प्रस्तुत्या वयं नूनं कृतज्ञाः सम्प्रतम् अस्माभिः साकं वर्तन्ते सूरतस्थानीया गुर्जर राज्यस्य कविताकामिन्यः डॉक्टर रीता त्रिवेदी महाभागाः आधुनिक संस्कृत साहित्य क्षेत्रे भवतीनां महत्वपूर्णं योगदानं वर्तते भवतीनां द्वौ काव्यसङ्ग्रहौ श्रेष्ठ पुस्तक पारितोषिक विभागे गुर्जर साहित्य अकादम्या पुरस्कृतौ जातौ अहम् अनुरुन्धे विदुषी कवयत्री रीता त्रिवेदी महाभागा अनया पंक्तया रतिः यस्या सदा काव्ये काव्ये यस्या मतिः सदा रतिः यस्या सदा काव्ये काव्ये यस्या मतिः सदा शारदा कीर्तन कामाया रीतां ताम् आह्वयाम्यहम् स्वागतं रीतां त्रिवेदी महाभागा स्वरः श्रूयते हां श्रूयते सर्वेभ्यो नमो नमः महर्षि व्यासदेव राष्ट्रीय प्रत्यय विद्या गवेषणा केन्द्रस्य सर्वे स्वजनाः परम आदरणीय आचार्यवर सत्पथी जी परम आदरणीय सभाध्यक्षा लीना महोदया परम आदरणीय विश्वाल जी मान्य
मान्यः बुद्धेश्वर जी, सर्वे काव्यरसिकाः मित्रवर्य च। अद्य अहं भारतीयजनानां गौरवगाथां प्रस्तौमि। गुर्जर प्रदेशस्य स्वरकोकिला प्रीतिपुजारा समीपे एतत् दृष्टता अहं प्रस्तौमि। वयं भारतीया, वयं भारतीया, वयं भारतीया, वयं भारतीया, जीवे शिवः अन्वेष्याम, वयं भारतीया, जीवे शिवम् अन्वेष्याम, वयं भारतीया, वयं भारतीया, वयं भारतीया, भाषानैका अनेक धर्मा, सर्वे समरूपधारा, कर्मयोगे हि कृत्वा कार्यं रचयामो जीवनगाथाम्। वयं भारतीया, वयं भारतीया, स्वाध्यायशीलाः सेवायुक्ताः, क्षमाभावेन युक्ताः, स्वाध्यायशीलाः सेवायुक्ताः, क्षमाभावेन युक्ताः, गंगा यमुनी संस्कृति वाहकाः, वयं भारतीयाः, गंगा यमुनी संस्कृति वाहकाः, वयं भारतीयाः, वयं भारतीयाः, वयं भारतीयाः। गंगा अस्माकं नदी नास्ति, दीर्घा संस्कृत्याः गाथा, गंगा अस्माकं नदी नास्ति, दीर्घा संस्कृत्याः गाथा, हिमालयात् उन्नता वयं, हिमालयात् उन्नताः, वयं भारतीया, वयं भारतीया, वयं भारतीया। हाँ श्रेणु कह, हाँ कह। नहीं मु आज गोटे कवि सम्मेलन चलछि, मु सेथिरे अछि। मु काली नेबे बोली कहि देछि पिला माननकु, ग्रुप रे अवश्य कहिनी, तांको आगे टेक्स्ट पठेइ सारले मु क्लास नेबी तापरे। यदि नबो तो नहीं जा आज। हो हो ठीक अच्छे, मु काली नेबी आज नेबिनी। तांको बही न देले कोन पाठ पढेबे, बही आगे देबी तापरे पढेबे। शेषं विज्ञानेन वृद्धिः अस्माकं बुद्धिज्ञान प्रधाना, विज्ञानेन वृद्धिः अस्माकं बुद्धिज्ञान प्रधाना, वयं भारतीया, वयं भारतीया, वयं भारतीया, वयं भारतीया। नमो नमः सर्वेभ्यो। बहुशः धन्यवादः भगिनी। भवतीभिः प्रस्तुतं काव्यं सुन्दरं मनोहरं चासीत्। वयं भारतीयाः, वयं भारतीयाः, जीवे शिवः अन्विष्यामः, वयं भारतीयाः। भवत्यः काव्यगीता नूनं कृताः वयं भवत्यः काव्यपादपस्य मधुरा छायाम् आश्रित्य काव्यकलास्वादं प्राप्नुमः वयं। पुनः धन्यवादान् ज्ञापयामि। अधुना संस्कृत सेवारता काव्यसुन्दरीं सुरभारतीं वागपुष्पै मण्डयितुं केन्द्रीय विश्वविद्यालय तिरुपतितः अस्माभिः साकं संलग्ना सन्ति डॉक्टर श्वेत पद्मा शतपथी। भवत्यः कल्पलता एवं काव्यभैरवं पुस्तके आधुनिक संस्कृत साहित्य क्षेत्रं वर्धितवन्ति। श्लोकेन एकेन आह्वानं दीयते। श्वेत पद्मासना देव्यः
श्वेतपद्मासना देव्यः सरस्वती गुणकीर्तन गायिका श्वेतपद्मासना देव्यः गुणकीर्तन गायिकां श्वेतपद्मां काव्यपाठाय प्रार्थये प्रीतिपूर्वकं श्वेतपद्मासनं अधुना काव्यपाठाय आमन्त्र्यते। श्रूयते? आम् श्रूयते। न श्रूयते? उच्यताम्। गुरु ब्रह्मा गुरु गुरुदेवा महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। गुरवे नमः। लीलाचलनिवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सर्वेभ्यो नमो नमः। श्रूयते वा न? आं श्रूयते। मान्याः प्राक्तनकुलपतयः मान्यमान्याः प्राक्तनकुलपतयः अतिमहाभगाः परमपूज्याः मम विदेशसरङ्गे महाभागाः अत्र उपस्थिताः गुरुकल्पाः अन्ये विदुश्च 259 बरोबर। वयं प्रदत्तवान् भगवन्तः सर्वे तदर्थं धन्यो अस्मि। मम विषयः अस्ति स्वातन्त्र्यम्। पृथिवी भ्रमति शीघ्रं सम्पूर्णे सौरमण्डले स्वातन्त्र्यम् अस्ति सर्वेषां नक्षत्र ग्रह राशीनां स्वातन्त्र्यम् आप्नोति विवर प्रमुखा रात्रं जले स्थित्वा उपायति सो पूर्णः निर्माणे प्रसिद्धः कवीश्वरः सुतन्त्रास्ते नृत्यस्ते प्रतिभावता तं वाञ्छति गानां पूज्यः विश्वनियन्त्रकः क्रीडां करति सर्वत्र स्वाधीनयं वसुन्धरा स्वातन्त्र्यम् अमृतं प्रोक्तं स्वातन्त्र्यं जीवनप्रदम् स्वातन्त्र्यस्य
तदाहानि न भवेत् प्राणिनां भुविः तश्च नारीणाम् अक्षुण्णः तो स्वतन्त्रता तेन नूतनं ईश्वरस्य निर्माण अभितः खलु स्वतन्त्र स्वतन्त्र नारी शक्तिः विराजता तं विश्वस्य सर्वत्र शान्ति शान्ति तथा पीडं प्रतिभा मार्गे बाधा काचनानो भवेत् तदर्थं सकलं कार्यं जयतु श्री स्वतन्त्रता। धन्यवादः महाभागः। धन्यवादः। रसभावभरितं प्रसादगुणयुक्तं राष्ट्रभावभरितं काव्यं श्रुत्वा एवं भवति अस्माकं सुकन्या। प्रीति हाँ जी इयं भवति अस्माकं अत्यंत प्रिया भगिनी सत्पतिवर्याणाम् एव तनुजा। अस्तु साक्षात् सरस्वती स्वरूपा। आम् सर चालयन्तु अग्रे चालयन्तु। धन्यवादः। रसभावभरितं प्रसादगुणयुक्तं राष्ट्रभावभरितं काव्यं श्रुत्वा नूनम् आनन्दितः वयं, धन्यः वयम्। अधुना अग्रे गमिष्यामः। अस्माभिः साकं संलग्नः सन्ति दुमदुम मोतीझील रवीन्द्र महाविद्यालय कोलकातातः सुकन्या भट्टाचार्य। एते संस्कृत विभागे प्राध्यापिकारूपेण कार्यभारं वहन्ति। आधुनिक अनुआधुनिक संस्कृत साहित्ये नैकानि शोधपत्राणि एताभिः लिखितानि सन्ति। She has also written a book titled Keshav Chandra Das in Tradition of Sanskrit Short Stories. तर्हि आगच्छन्तु वयं शृणुमः युवा कवयित्री डॉक्टर सुकन्या भट्टाचार्य। सुकन्या। सर्वेभ्यः नमो नमः। मम कवितायाः शीर्षकम् अस्ति कर्गद मुद्रा दयन्ति समय पवने। अधुना स्थाल्यां स्फुटति राजनीति तण्डुलं ग्रामो नारीणाम् अपि सरलता केषामपि रक्तनयनै बिभ्रष्टा देशभक्ति राजनीति चुल्लिकायां धूमायिता मर्मदाहि काल नयन जलसिक्तं निर्वाचन फलम् जनसभातः प्रत्यावर्तन्ते जनाः उदरे कुक्कुटान्यं मुखे पथधूलयः छूते एकशत मुद्रा नेत्रिमुखात् के शब्दा बहिराविर्भूता न ज्ञातम् युद्धपूर्वात् विजयोत्सवेन उल्लसिता जनता भिक्षुक वदति अहमपि दलकर्त्री श्मशान गिर्हाणां कथां किं वदामः मन्त्रिपदम् अधिकृत्य तेषां विवादः दिल्लीनगरीं यावत् प्रतिध्वनितः भिक्षुक वदति अहमपि दलकर्त्री श्मशान गिर्हाणां कथां किं वदामः मन्त्रिपदम् अधिकृत्य तेषां विवादः दिल्लीनगरीं यावत् प्रतिध्वनितः अद्य विद्यालये न कोऽपि दृश्यते छात्राणां मध्याह्नभोजनमपि तत्रैव दास्यते एस्प्लेनेडाञ्चले राजसभास्थले रात्रौ भोजनालयेषु भोजनं नास्ति मद्यशाला शून्यमदिरा नगरकुकुराश्चतुराः ते जानन्ति कुत्र स्तूपीकृतं कुक्कुटछागलादीनाम् अस्ति समय अधुना कृष्ण समुद्रः तत्र तिमिः अन्धः मीनाः अन्धाः रात्रिपथेषु गच्छन्ति दूरनगरं त्रिकाष्ठगदाः तीक्ष्णखड्गाः नेतृवर्गस्य मुखे अहिंसं हास्यं प्रभातवृत्तपत्रेषु मुद्रितं निर्यातितमनुष्याणां निरुपायमुखं देशस्य गणतन्त्रं विश्वश्रेष्ठम्
पर्गद मुद्रा डयन्ति समय पवने वंशदण्डं धृत्वा जना धावन्ति तेषां चयन। पर्गद मुद्रा डयन्ति समय पवने वंशदण्डं धृत्वा जना धावन्ति तेषां चयन। पुनः पृच्छन्ति द्रव्याणां मूल्यं कथं वर्धते आपणे आपणे। धन्यवादाः। धन्यवादाः। महाभागाः भवतीभिः प्रस्तुता काव्यवैखरी रसभावपरिपूर्णा मधुरा च आसीत्। आधुनिकसमयस्य केचन दूषणानि भवतीभिः काव्यमाध्यमेन आनीता। वयं सर्वे नूनम् अनुगृहीतः। पुनरेकवारं धन्यवादः। धन्यवादः। अधुना रायगंज विश्वविद्यालय रायगंजतः अस्माभिः साकं संलग्ना सन्ति प्राध्यापिका शिवली बर्मन्। इमा संस्कृत अनुरागिण्यः वर्तन्ते एवं संस्कृतकाव्ये एतासां सविशेषा रुचिः वर्तते। संस्कृतसेवायै समर्पिताः प्राध्यापिका शिवली बर्मन् महाभागा स्वकाव्यप्रस्तुत्यर्थम् अनुरुध्यन्ते। शिवली बर्मन् जी। सर्वेभ्यः गुरुवर्गेभ्यः नमो नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुरेव महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरुवे नमः। व्यासश्री परिवार पक्षतः महति कवि सम्मेलने सुयोग्यं प्राप्य आनन्दितोऽस्मि। राष्ट्र संरक्षणे ये वीराः अहर्निशं जागरूकाः तेभ्यो मम इदं शब्दमानि। धन्याः वीरपुत्राः। धन्य सा जननी जातु तादृशस्य पुत्रस्य गर्भस्य ब्रह्मति विजने देहाभ्यन्तरे स्वपुत्रस्य आयुष्कामिनी। कदाचित् कृष्णलतकधारायाम् आनन्दस्य अविच्छिन्नं धारा अनुभवति। এটা ওইকার মুদ্রা এই বিড়ি ফুটটা मन्नोऽहं पुत्रः परिवारस्य ग्रामस्य प्रदेशस्य सर्वोपरि मानवकुलस्य पादपशमः सर्वकष्टं मस्तके कृत्य आश्रितेभ्यः प्रददाति सुखम्। अंगारकमलं नीलकण्ठतुल्यः पिबति सानन्दं प्रददाति अम्लजानं विश्वजनता प्राणदाय। स्वपत्नीं विहाय सर्वे सम्पत्तिं रक्षति। प्रवाहायं प्राणप्रियाः चक्षुषः विप्रलम्भलोकधारा जनयति अपरिमितक्रियाणि। आनन्दाश्रुधारा स्वपुत्रं पुत्रीं च विहाय तिष्ठति बहुदि। यत्र दुर्दान्तदैत्यस्य मृत्युविभीषिका प्रतिपदम् अनुप्रियते। काश्मीरशिखरोपरि तुषाराणां कर्कशतं सानन्दं स्वीकरोति। स्वार्थचिन्तां विहाय परार्थे दत्तप्राणाः जैः गायति माता। भूमिः पुत्रह्यं पृथिव्यां प्रतिरुद्धाय प्रार्थयति। सर्वे भवन्तु सुखिनः। धन्याः वीरपुत्राः देशमातृकायाः रक्षकाः। कीर्तिमतं भवतां चरणकमले नमामि सततं। पुनः एकवारं गुरुवर्गेभ्यः नमो नमः। धन्यवादः। प्रणमामि। धन्यवादाः महाभागाः। भावसागरे निमज्जिताः वयं भूरि भूरि धन्यवादाः। अधुना कविसमवायस्य अन्तिमं सोपानं प्रति वयं गमिष्यामः। अस्माभिः साकम् एका नवोदिता कवयत्री छात्रा अस्मिन् काव्यमञ्चे उपस्थिताः सन्ति। प्रयागराजतः सुश्री श्रुति संस्कृति आचार्य बनमाली विश्वाल महाभागानां तनया इयं श्रुति सा संस्कृत अनुरागिणी वर्तते।
प्रयागराज केन्द्रीय अकादम्याः 12 कक्षायाः छात्रा अस्ति। संस्कृत एवं हिंदी भाषायां भवती काव्यसर्जनं करोति। युवा वयसि एव हिंदी संस्कृत कवि समवायेषु बालकाव्य समवायेषु नैकानि काव्यानि प्रस्तुतानि। अस्मिन् व्यासश्री परिवार अयं व्यासश्री परिवारः सर्वदा युवा प्रतिभां प्रोत्साहयति। श्रुति संस्कृति युवा प्रतिभाम् अहं काव्यपाठाय आकारयामि। श्रुति। नमः सर्वेभ्यः। अहं श्रुति संस्कृतिः स्वतन्त्रतायाः अमृत महोत्सवावसरे व्यासश्री परिवारेण आयोजिते अस्मिन् राष्ट्रीय कवि सम्मेलने राष्ट्रचेतना सम्बद्धाम् एकां कवितां प्रस्तौमि। मम कवितायाः शीर्षकं तदेव मे हिन्दुस्तानम्। विश्वे चात्रैव विद्यते सर्वबृहत् लोकतन्त्रं पुनः प्रत्येकञ्च मानवोऽत्र मातुरेव भारत्याः सन्तानः। मुकुटायमानो यत्र स्वयमेव विशालो हिमवान् पादौ प्रक्षालयत्यपि सागरः शक्तिमान्। अतिथिदेवो भवेति चातिथीनाम् आदरः सम्मानः वसुधैव कुटुम्बकम् इत्यस्माकम् अस्ति महान् स्वनः। ऊर्जावान् वर्तते चात्र ग्रामीणो वा जनो नागरिकः। अत्रैव गुञ्जितो घोषः जयतु सैनिकः जयतु कर्षकः। अत्रैव लभते नारी देवी वत्सम्मानम्। अत्र बालः कृष्णवच्च मन्यतेऽपि नित्यम्। अत्रैवास्ति बहूनांच बहुविधो धर्मः। सर्वधर्म समन्वयः सिद्धान्तः परमः। अत्र भिन्ना भिन्ना जातिः भिन्नं सम्भाषणम्। एकता चानेकतायां वर्ततेऽभिज्ञानम्। अत्र श्रोतुं लभ्यते च भजनम् अगानम्। गुरुग्रन्थ गीता पुराणानां क्वचित् सम्मिश्रणम्। प्रेम्णैवात्र सन्तिष्ठन्ते सर्वधर्मजनाः। ईसायो हिन्दवः सिखाः क्वचित् मुसल्मानाः। अत्र ऋषिमुनीनां च तपस्यार्थ ध्यानम्। पुराणोपनिषदां च वेदानां च ज्ञानम्। अत्र प्रह्लादस्य भक्तिः नित्यं शोभमाना। नृसिंहक्रोधेन चात्र धरा कम्पमाना। अत्र जातो हरिश्चन्द्र इव सत्यव्रतः। महानासीत् शासकोऽपि पूज्यते च महादेवो विषपानरतः। श्रीरामस्य मर्यादायाश्चात्र गुणगानम्। स्ववचन पालनार्थं त्यज्यते जीवनम्। भक्तादर्शो हनुमानस्तु स्वयं रामभक्तः। अभिमानो रावणस्य क्वचित् चूर्णीभूतः। भीष्माटल प्रतिज्ञाया उदात्तम् आह्वानम्। अत्र पुनः श्रीकृष्णस्य गीतावरदानम्। अत्रोत्पन्नाः बलवन्तः पाण्डवभ्रातरः। कौटिल्यः कूटनीतिज्ञः चाणक्यः चतुरः। अत्र बाणा अर्जुनस्य कर्णस्य च दानम्। धनानन्दसदृशस्य मानवहिंसनम्। आर्यभट्टस्य शून्येन सहजो गणितः। आयुर्विद्या प्रदाने च चरकः सुश्रुतः। शासकानां शिरोमणिः धर्माशोकः तथा चण्डाशोकः। अक्बरो महानत्र चक्रवर्ती मोगल शासकः। धरित्रीं च मण्डितवान् चौहान पृथ्वीराजः। अत्र महाराणा वीरः शिवाजी च साहसस्य सूर्यः। अत्र ताजमहलोऽस्ति प्रेम्णः उपहारः। अंग्रेजीय क्रूर कुकृत्यानाम् अपमानो घोरः। आजाद भगत सिंहयो महद बलिदानम्। राष्ट्रपितुर् गान्धिनोऽत्र अहिंसाभियानम्। समाज संस्कारे दृढ़ा यत्राहिल्याबाई। शूरतायां झांसीश्वरी राज्ञी लक्ष्मीबाई। स्वर्ण रजतेभ्योऽधिकं सत्कर्मणो मूल्यम्। इतिहासः स्वर्णिमोऽत्र भविष्यम् उज्ज्वलम्। अनुपमं सुन्दरं च नित्यं वर्तमानम्। पराभूतम् अज्ञानं तु विजयी च ज्ञानम्। अत्र जीवन मूल्यानां महत् समुत्थानम्। असत्यस्य अनीतेश्च किन्त्वत्र श्मशानम्। ज्ञानेनात्र विनष्टोऽस्ति अज्ञानान्धकारः। गुरुः साक्षात् क्वचित् चन्द्रः क्वचित् दिवाकरः। अत्र द्वीपे सुप्रसिद्धे
लाक्षद्वीपं तथा चाण्डामानः विशाला मरुभूमिश्च खारनाम्नी पुनः। अत्रैव यमुना शुभा पावनी च गंगा नित्यं प्रवाहमानाश्च सरितश्च पूताः। अत्राद्भुतं प्राकृतिकं सौन्दर्यं परमम् आधुनिक विज्ञानेषु विज्ञानं प्राचीनम् युग युगान्तराणां च मिलन्त्यत्र संस्कृतयो नैकाः तारयन्ति भववैतरणीं क्वचित् धर्मनौकाः। रामानुजो वैज्ञानिकः रामनः कलामः यत्प्रयासैः राष्ट्रस्यास्ति वैज्ञानिको विकासः परमः। अत्र रवीन्द्रनाथेन प्रतिष्ठिता साहित्यस्य कीर्तिः बुद्ध विवेकानन्दयोः उपदेशे प्रसारिता शान्तिः। अत्र सन्दृश्यते नित्यं नवानुसन्धानं सफलम् इसरो नाम्ना मङ्गलस्य यानम्। अत्राभूतपूर्वं शौर्यं सेनासैनिकयोः अत्राभूतपूर्वं ज्ञानं ऋषिमनीषयोः। अत्र जनिम् अलभन्त शूरो वीरो विद्वान् अत्र प्रत्येकं जनोऽस्ति संस्कारैर्धन्वान्। प्रगतिर्दृश्यतेऽप्यत्र नित्यं प्रतिक्षेत्रम् अस्मद्राष्ट्रं नमत्यद्य सम्पूर्णं च विश्वम्। यस्य विश्वे प्रतिष्ठितं सर्वोत्तमं स्थानं तदेवास्ति महत्तमं मम हिन्दुस्तानम्। व्यक्तित्वं च महत्तमं विश्वायत्तं दयते गगने यस्य सफलतायानम्। वर्धितं संस्कारैर्येन धराव्याश्च मानं तदेवास्ति महत्तमं मम हिन्दुस्तानम्। धन्यवादाः। बहुत शोभनम, बहुत शोभनम। शोभनम्, अतीव शोभनम्। तदेव मे हिन्दुस्तानं। सुन्दरं मनोहरं रमणीयं प्रसादगुणयुक्तं काव्यं प्रस्तुतं। भारतस्य सुन्दरी गरिमापूर्णा छवि दर्शिता काव्यमाध्यमेन श्रुति संस्कृत्या भूरि भूरि धन्यवादान् वितरामि। शारदा देव्याः कृपा प्रसादेन भवती अपि संस्कृत काव्य क्षेत्रं नितरां वर्धयतु इति प्रार्थये। अन्ते यदि अनुमति चेत् काव्यमेकम् अहमपि श्रावयितुं गृहे षडङ्गी महाभागः। कथं न अस्तु। शीर्षकम् अस्ति सुरभारती मे रक्षणीया। गीतिमाध्यमेन गीतिकाव्यं शृण्वन्ति कवि। संस्कृतिः पोषिका भुवि सुरभारती मे रक्षणीया। वेदमूला विज्ञानमयी सुरभारती मे रक्षणीया। हानौ च यस्याः बन्धो वयं हीनः भविष्यामः। विनाशे यस्याः सत्यं वयं नष्टः भविष्यामः। संस्कृति पोषिका भुवि सुरभारती मे रक्षणीया। वेदमूला विज्ञानमयी सुरभारती मे रक्षणीया। कीदृशी सुरभारती? सौभाग्यलक्ष्मीमा दधन्तीं ज्ञानगङ्गां प्रवाहयन्ती समुन्नतिं संकामयन्ती सुरभारती मे रक्षणीया। वेदमूला विज्ञानमयी सुरभारती मे रक्षणीया। संस्कृति पोषिका भुवि सुरभारती मे रक्षणीया। साम्प्रते काले जनाः दृश्यन्ते धनाय मानाय सदा पदाय धावन्ति जनः। चन्द्रोपरि गतः जनः किं किं न साधयन्ति ते। पारयन्ति मनोजाः विकासशृङ्गाणि सद्य किन्तु दग्धचित्तः तथापि ते क्षणे क्षणे नवा चिन्ता। दग्धचित्तः तथापि ते क्षणे क्षणे नवा चिन्ता। दिशाहीना यथा पार्थः पदे पदे ते संदिग्धः। स्वतेजांसि प्रदर्शनाय धावन्ति श्वानवत् कदा। गर्जन्ति व्याघ्रवत् कदा कदा भीता यथा हरिणः। व्याधिदूनं मनो मम भारतं कीदृशं जातं।
व्याधिदूनं मनो मम भारतं कीदृशं जातं युवानः चेतनाहीनः बालकागानहीनाः सर्वविद्या विशारदः शारदा सेवकः कथं प्रशंसा मोहरोगेण ज्वरायिता दिद्रक्ष्यन्ते प्रशंसा मोहरोगेण ज्वरायिता दिद्रक्ष्यन्ते व्याधिदूनं मनो मम भारतं कीदृशं जातं पंडितः खण्डिता भुवि भुजङ्गा एव भर्तारः शृगालैश्चाल्यते राज्यं सिंहा तथापि मौनाः भग्नशीलातले शृणु क्रन्दति कोमलावल्ली व्याधिदूनं मनो मम भारतं कीदृशं जातम् अद्यापि कंपिता सभा दुःशासन नग्न नृत्यैः क्रोशति याज्ञसेन्यद्य भीष्मः निमीलिताक्षाः न्यायवेदानपुंसकः न्यायदेवी यथा बधिरा व्याधिदूनं मनो मम भारतं कीदृशं जातं व्याधिदूनं मनो मम भारतं कीदृशं जातं मानवीया गुणालुप्तः यन्त्रीकृता इव मानवा कल्याण भावनामृता पुत्र शान्ति पयस्विनी व्याधिदूनं मनो मम भारतं कीदृशं जातं व्याधिदूनं मनो मम भारतं कीदृशं जातं समाधानं संस्कृते एव भवति संस्कृतं केवलं मन्ये रक्षिष्यति नो जीवनं संस्कृते राष्ट्रनीतिः संस्कृते विश्वबन्धुता राष्ट्रनिर्माण कामनापि संस्कृते सुसमाहिता संस्कृति पोषिका भुवि सुरभारती में रक्षणीया वेद विज्ञान मूलायं सुरभारती में रक्षणीया व्यास भाषौ च कालिदासः भारवी माघहर्षादयः गद्यपद्येषु निर्माय वर्धयन् भारती गाथाम् रम्य रामायणं पठेत् गीतासु गीता कर्तव्या पयः पानं पुनः तस्याः गीतायाः साम्प्रते काले भवनीयम् संस्कृति पोषिका भुवि सुरभारती में रक्षणीया अन्ते कथयामि अहं मया अद्य वक्तव्यमस्ति सभामध्ये मया किञ्चित् वक्तव्यमस्ति मया अद्य वक्तव्यमस्ति हाँ कुहतु आज्ञा अच्छे अच्छा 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 हाँ ताहले मु आज गला फेरिला बेले यूनिवर्सिटी रु नहीं छी आपन पाखर आज्ञा आज्ञा ठीक अछि 5टा परे फेरिबी मु आपन को रिंग करके एठु बाहर आज्ञा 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 बहुत धन्यवाद संस्कृति पोषिका भुवि सुरभारती में रक्षणीया वेद मूला विज्ञानमयी सुरभारती में रक्षणीया सुरभारती में रक्षणीया सुरभारती में रक्षणीया वाह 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 अत्यंतं शोभनम् धन्यवाद अत्यंतं शोभनम् अत्यंतं शोभनम् इदानीम् अध्यक्षः यदि सन्ति वाक्यद्वयेन एव अध्यक्षः समयः अपि जातः वाक्यद्वयेन आशीर्वचनं प्रयच्छन्तु अध्यक्षः एव उत्तरं कविता
बहुत सुंदरम आसीत् स्मृतिपुराण महोदयं को हम न जाने कहि शक्ति है हम तस्याः अभिनन्दनं करोमि च मम समीपे शब्दाः एव न सन्ति इति अहं चिन्तयामि। आशीर्वचन नहीं यत्र एते षडङ्गी महोदय षडङ्गं यो यः कोऽपि षडङ्गं वेदं जानीते पाठयति च स एव षडङ्गी भवितुम् अर्हति स षडङ्गी एव सारङ्गी इति अहं मन्ये। तस्मात् नहीं मैडम सरंगी, एक्चुअली सारंगी नहीं सरंगी। सरंगाना सरंगाना में अधिकारी सरंगी इति षडङ्गी एव अंगेषु अधिकारी। अस्माकं मार्गदर्शकाः भवन्ति शतपथी शतपथानामेव ते तावत् मार्गदर्शकाः। तेषां सत्पथे एव भवन्तः सर्वे गच्छन्ति इति बहु सुन्दरं बहु अद्य बहु दिवस वस्तुतः यदा तदा गच्छामि एव किन्तु बहु दिवसानन्तरम् एतत् यदा स्मृतिपुराण महोदय एव तत्र आसीत् गुजरात विश्वविद्यालये यत्र जातं गुजरात विश्वविद्यालये पुनः साहित्य सम्मेलनम् आसीत् तत्रापि एषा स्मृतिपुराण एव आसीत् अहं सम्यक् स्मरामि तस्यां अहं तु वस्तुतः तां मिलितुम् इच्छामि न जाने कथं मिलितुं नाम फिसिकल् अहम् आगच्छामि महोदय अस्माकम् एकं कुटुम्बमेव वसुधैव कुटुम्बकम् इति अस्माकम् आदर्शः किन्तु अस्माकं संस्कृतपरिवारः एव अस्ति तस्मात् आभारत सर्वेभ्यः प्रान्तेभ्यः अत्र मया यत् श्रुतं तेन मम तत्कर्मं जातु आशीर्वचनं दातुं मे क्षमता अस्ति वा न वा इति न जाने किन्तु वयसा ज्येष्ठा तस्मात् अधुना अहं 82 वर्षीया तस्मात् केवलं वयसः अधिकारेण आशीर्वादान् यच्छामि। सत्पथि वर्गाणामेव सत्पथि महोदयानां मुखारविन्दं वाक्यते। नहीं मम किमपि वक्तव्यं नास्ति भगवत्या कृतं सर्वं न किञ्चित् अवशिष्यते। श्रूयते भगवत्या कृतं सर्वं न किञ्चित् अवशिष्यते। भगवतीभिः सर्वं साधितम् अस्माकं किमपि साधनीयं नास्ति कथनीयं नास्ति सर्ववर्यं सर्वाभ्यः नमो नमः सतीभ्यः नमो नमः सरस्वतीभ्यः नमो नमः प्रणो देवी सरस्वती वादेवीर्वादिनीवती वीणा मधुश्रवम् उदयं सुनृता यज्ञं ददे सरस्वती बहुवर्णः सरस्वती सा सरस्वती श्रुतिवासी विजयता धन्यवादः नमस्कारः। अस्तु तर्हि इदानीं तु धन्यवादस्य कालः समागतः अस्माकं पुनश्च चतुर्थसत्रमस्ति द्विवादने अहम् अनुरुन्धे सर्वाः भवत्यः तत्रापि आगच्छन्तु तत्रैव वयम् एकत्रीभूय एव श्रोष्यामः काव्यभारतीम् इदानीम् अस्माभिः सह जितावत् जे कृते युवकानां कृते तदधिवेशनं तत् अधिवेशनं जूनां कृते स्वतन्त्रतया एव प्रदत्तमस्ति संस्कृत युवभारती इति तत्र पेन्ना महोदय मधुसूदन पेन्ना महोदय आगमिष्यन्ति अध्यक्षं वक्ष्यन्ति अस्माकं श्रीजगन्नाथ संस्कृत विश्वविद्यालयस्य मान्यः कुलपतयः भोतृ महोदयाः समागमिष्यन्ति तत्रैव वयं सर्वे सम्मिलिताः भवामः श्रोष्यामः काव्यभारतीम् इदानीं तु अत्र त्रिवादने अद्यैव अत्रैव लीग् समानम् तदेव लीग् समानमेव केवलम् इदानीं वयं सर्वे मध्याह्नभोजनार्थं गमिष्यामः केवलम् एकेन वाक्येन
अहम सर्वेषां चरणारविन्दे धन्यवाद पुष्पांजलिं प्रयच्छामि येषां प्रसादात् सकलेषु जाता काव्यस्य शास्त्रस्य महान् विकासः तेषां तासां कवीनाम् अभिनन्दनाय ये सार्प्यते अक्षर पुष्पमाला ये सार्प्यते अक्षर पुष्पमाला। सर्वाभ्यः धन्यवादाः। बहु कष्टं स्वीकृत्य संस्कृत भारतीम् अग्रे सारयितुं भवत्यः एव कटिबद्धाः। एतदर्थं पुनः पुनः व्यासश्री परिवारः भवतां चरणारविन्देषु प्रणतिततिं प्रयच्छति। अस्तु, मिलामः पुनश्च चतुर्थ सत्रे यत्र तावत् यूनां सा दृष्टि भवति संस्कृतस्य प्रति राष्ट्रस्य प्रति तत् वयं कविता माध्यमेन श्रोष्यामः। अन्तिमे च प्रमोद चंद्र मिश्र महोदयानां मुखारविन्दात् काव्य समीक्षणं वयं श्रोष्यामः। अनेनैव प्रकारेण कार्यक्रमः प्रचलिष्यति। अस्तु, इदानीं तु भवन्तः सर्वे मध्याह्नभोजनार्थं गच्छन्तु। पुनश्च साक्षात् त्रिवादने नाम 2:50 50 मध्ये एव जयन् भविष्यति। साक्षात् त्रिवादनात् कार्यक्रमस्य प्रारम्भो भविष्यति। सर्वेभ्यः नमो नमः। जयतु भारतं, जयतु संस्कृतम्।